ऋणमोचन मंगलस्तोत्रम् मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावरोधकः लोहितो लोहिताख्यश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः करतापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि मम अशेषमरिणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽपमृतवः भयकलेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रधुराराध्य भोगमुक्तिजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यं दुःखेन शत्रूणां च भयात्ततः एभिर्द्वादश श्लोकैर्यः स्तोति च धरासुतं महतीं श्रियमापनोति हयपरो धनदो युवा इति श्रीस्कन्दपुराणे भार्गवप्रोक्तं ऋणमोचन मंगलस्तोत्रम् मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावरोधकः लोहितो लोहिताख्यश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः करतापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं तं मंगलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत्
पठनीयं सदा निभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि मम अशेषमरिणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽहपमृतवः भयकलेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रधुराराध्य भोगमुक्तिजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यं दुःखेन शत्रूणां च भयात्ततः एभिर्द्वादश बहि श्लोकैर्यः स्तोति च धरासुतं महतीं श्रियमापनोति हयपरो धनदो युवा इति श्रीस्कन्दपुराणे भार्गवप्रोक्तं ऋणमोचनमङ्गलस्तोत्रम् मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माभरोधकः लोहितो लोहिताख्यश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः करतापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवापनुयात् धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहं स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि मम अशेषमरिणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येऽहपमृतवः भयकलेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रधुराराध्य भोगमुक्तिजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन गृहराजो महाबलः पुत्रान् देहि धनं देहि
त्वामस्मि शरणं गतः ऋणदारिद्र्यं दुःखेन शत्रूणां च भयात्ततः एभिर्द्वादश श्लोकैर्यः स्तोति च धरासुतं महतीं श्रियमापनोति हयपरो धनदो युवा इति श्रीस्कन्दपुराणे भार्गवप्रोक्तं ऋणमोचनमङ्गलस्तोत्रम्।